परमात्मने नमः। अथ पञ्चमध्यायः कर्मसन्न्यासयोगो। अर्जुन उवाच, सन्न्यासं कर्मणं कृष्ण पुनर्योगं च संशसि, यत्श्रेयायेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच, सन्न्यासः कर्मयोगश्च निःश्रेयसकराभुभौ, तयोस्तु कर्मसन्न्यासा कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति, निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमोच्यते। साङ्ख्ययोगौ पृथक् बालः प्रवदन्ति न पण्डितः, एकमप्यास्तितः सम्यक् उभयोर्विन्दते फलम्। यस्सङ्खे प्राप्यते सानम् तद्योगैरपि गम्यते, एकं सङ्ख्यं च योगं च यः पश्यति स्वपश्यति। सन्न्यासस्तु महाबाहो दुःखं माप्तुम् अयोगतः, योगयुक्तो मुनिर्ब्रह्मम् अचिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः, सर्वभूतात्मभूतात्मा कुर्वन्नापि न लिप्यते, नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववि। पश्यन् शृणन् श्वसन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलापन् विसृजन् रोहन् उन्मीषन् निमिषन्नपि। इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति सः। लिप्यते न स्वपापेन पद्मपत्रमिबाम्भसा, आयेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि। योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये, युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कामकारेण फले सक्तो निबध्यते, सर्वकर्माणि मानसा सन्न्यास्यास्ते सुखं वशे। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्, न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभु। न कर्मा फलसंयोगं स्वभावस्तु प्रवर्तते, नादते कस्यचित् पापं न चैव सुकृतं विभो। अज्ञानेनामृतं ज्ञानं तेन मुह्यन्ति जन्तवः।
ज्ञानेन तु तदज्ञानम् येषां नाशेतमात्मनः येषां आदित्यवज्ज्ञानम् प्रकाशयाति तत्परम् तद्बुद्धय तदात्मानम् तन्निष्ठा सत्परायणः गच्छन्त्या पुनरावृत्तिम् ज्ञाननिर्भूतकळमषः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिने सुने चैव सुपाके च पण्डितः समदर्शिनः इहैव तैर्जितः सर्वो ये संसम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्माणि ते स्थितः न प्रभुस्य प्रियं प्राप्य नोद्विजत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेषु सक्तात्मा विन्दत्यात्मानि यत्सुखम् स ब्रह्म योगयुक्तात्मा सुखम् अक्षयमश्नुते यहि संस्पर्शजा भोगा दुःखयोनाय एव ते आजन्तवन्तकौन्तेय न ते शूरमते बुधा शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणा कामक्रोधोद्भवं वेगम् स युक्तः स सुखी नरः योऽन्तः सुखन्तराराम तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् वृषय्यः क्षीणकळमसः छिन्नदैधायतात्मानः सर्वभूताहिते रतः कामक्रोधावियुक्तानां यतीनां यतचेतसाम् अभीतो ब्रह्मनिर्वाणम् वर्तते विदितात्मना स्पर्शं कृत्वा बहिर्बाह्यां चक्षुषैवान्तरे भ्रुवोः प्राणपानौ समो कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धि मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमः